I would like you to close your eyes and bring your complete awareness on your breaths. Take one cleansing breath. Inhale and take it deeper. Exhale through your mouth. Now take second deep breath. Inhale, intending all the pure and positive energy going inside your body, permeating every part, every cell of your body with pure and positive energy. Exhale slowly through your nostrils. Take a third deep breath, inhaling pure divinely energy, permeating every part of your body. Exhaling all the toxic, stressful energy to your nostrils. Allow yourself to relax totally and completely. Now I would like you to bring your awareness on the root chakra, which is the base of your spine. Stay there for a few seconds. Now move up on the spine, going up to the crown chakra, Sahasrara chakra. Now bring your awareness from Sahasrara to your eyes. Allow every muscle to relax and let this relaxation spread through your whole body, every part, every cell of your body. Allow your facial muscles to relax. Let your body calm down. Your breaths are relaxed in rhythm with your heartbeat. In a few moments, I'm going to begin your session. I would like you to lie down. Allow yourself to relax. Complete faith in the power of healing. Surrender and accept the healing energy coming straight from divine and bringing all the desired changes in your life. You may feel certain sensations and discomfort in your body, which is going to be transformed with divine's pure, positive, joyful energy towards the end of the session. I'm about to begin your session and I'm gonna be quiet for some time.
You may keep your eyes closed until I tell you to open. The session will end with the sound of the singing bowl. Thank you. त्र्यंबकं सजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृता ॐ त्र्यंबकं सजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृता ॐ त्र्यंबकं सजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यंबकं सजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यंबकं सजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात् त्र्यंबकं सजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृता ॐ त्र्यंबकं सजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृता ॐ त्र्यंबकं सजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यंबकं सजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यंबकं सजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात्
त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्ष्यमामृता ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्ष्यमामृता ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्ष्यमामृता ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्ष्यमामृता ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्ष्यमामृता
ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृता ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात् ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात् ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात् ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृता ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृता ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात् ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात् ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात् ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृता ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृता ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात् ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम्
उर्वारुकमेव बंधनान् मृत्योर्मुक्षीयमामृतात्। ओम त्र्यंबकं स्यजामहे सुगन्धिम पुष्टिवर्धनम्। उर्वारुकमेव बंधनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यंबकं स्यजामहे सुगन्धिम पुष्टिवर्धनम्। उर्वारुकमिव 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 बंधनान् मृत्योर्मुक्षीयमामृतात्। त्र्यंबकं स्यजामहे सुगन्धिम पुष्टिवर्धनम्। उर्वारुकमिव बंधनान् मृत्योर्मुक्षीयमामृतात्। ॐ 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 त्र्यंबकं स्यजामहे सुगन्धिम पुष्टिवर्धनम्। उर्वारुकमिव बंधनान् मृत्योर्मुक्षीयमामृतात्।
त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृता। ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृता। ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात्। ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात्। ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात्। त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात्। ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृता। ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात्। ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात्। ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात्। त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात्। ॐ त्र्यंबकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात्।
ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात् ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात् ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात् त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात् ॐ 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 त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात् त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात् ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात् ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात् ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्ष्यमामृतात्
त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृता। ॐ त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात्। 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 ॐ त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात्।
त्र्यंबकं सजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बंधनान् मृत्योर्मुक्ष्यमामृता। ओम त्र्यंबकं सजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बंधनान् मृत्योर्मुक्ष्यमामृता। ओम त्र्यंबकं सजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बंधनान् मृत्योर्मुक्ष्यमामृतात्। ओम त्र्यंबकं सजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बंधनान् मृत्योर्मुक्ष्यमामृतात्। ओम त्र्यंबकं सजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बंधनान् मृत्योर्मुक्ष्यमामृतात्। ॐ त्र्यंबकं सजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बंधनान् मृत्योर्मुक्ष्यमामृता। ॐ त्र्यंबकं सजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बंधनान् मृत्योर्मुक्ष्यमामृता। ॐ त्र्यंबकं सजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बंधनान् मृत्योर्मुक्ष्यमामृतात्। ॐ त्र्यंबकं सजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बंधनान् मृत्योर्मुक्ष्यमामृतात्। ॐ त्र्यंबकं सजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बंधनान् मृत्योर्मुक्ष्यमामृतात्। ॐ त्र्यंबकं सजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बंधनान् मृत्योर्मुक्ष्यमामृता। ॐ त्र्यंबकं सजामहे
सुगन्धिम पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृता। ॐ त्र्यम्बकं स्यजामहे सुगन्धिम पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं स्यजामहे सुगन्धिम पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं स्यजामहे सुगन्धिम पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात्। त्र्यम्बकं स्यजामहे सुगन्धिम पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं स्यजामहे सुगन्धिम पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृता। ॐ त्र्यम्बकं स्यजामहे सुगन्धिम पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षीयमामृतात्। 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 ॐ
ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं स्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात्। I would like you to bring both your hands in Namaste position in front of your heart chakra. Rub them gently until you feel some warmth in your hands. Now place both your palms over your eyes. I would like you to pay your gratitude to yourself, your family, friends, divine, and all the beings on the planet Earth, all the celestial beings in the universe. In a few moments, when you come back to the present and open your eyes, you're going to notice all the joyful, positive, happy changes in and around you. In a few moments to come, hours and days to come, I would like you to bring your hands back to where they were and open your eyes slowly and slowly. Come back to the present moment feeling really good, positive, blissful. And if you would like to get up, take the right turn, do it very gently, and you may sit or lie down for some more time. Thank you so much. God bless you.